श्रीरङ्गनाथपादुकासहस्रं मुक्ता पद्धतिः अनुष्टुप् बद्धानां यत्र नित्यानां मुक्तानामीश्वरस्य च प्रत्यक्षं शेषशेषित्वं सामे सिद्ध्यदुपादुका वसन्तमालिका तव रङ्गधुरीणपादरक्षे विमला मौक्तिकपद्धतिर्विभाति सुहृदि त्वयि साधितापवर्गैः समये सङ्क्रमिदेव साधुकृत्या शरणागतसस्यमालिनीयं तव मुक्तामणिरश्मिनिर्झरौखैः ननु रङ्गधुरीणपादरक्षे जगदी नित्यमदैव मातृकाभूत अधिविष्णुपदं परिस्फुरन्ती नवमुक्ता मणिनिर्मलप्रकाशा परिपुष्यसि मङ्गलानि पुंसां प्रदीपचन्द्रकलेव पादुके त्वं निहिता नवमौक्तिका वलिस्त्वामभिधकाञ्चनपादुके मुरारेः नखचन्द्रमसां पदाश्रितानां प्रतिमा चन्द्रपरम्परेव भाति प्रमिदाक्षरा समदामुपैदि वपुषापि सदा भवदीयमौक्तिकमहश्चुरिता हरिपादुके हरिपदोद्भवया कनकापगा सुरपुरापगया मञ्जुभाषिणि तव रङ्गचन्द्रतपनीयपादुके विमला समुद्वहति मौक्तिकावलिः चरणारविन्दनखचन्द्रमण्डलप्रणयोपयातनवतारकारुचिं रथोद्धत चन्द्रचूडमकुडेन लालिता चारुमौक्तिकमयूखपाण्डरा रङ्गनाथपदपद्मसङ्गिनी लक्ष्यसे सुरधुनीव पादुके ये भजन्ति भवतीं तवैव ते मौक्तिकद्युतिविकल्पगङ्गया वर्धयन्ति मधुवैरिपादुके मौलिचन्द्रशकलस्य चन्द्रिकाम् उपजाति मुक्तामयूखैर्नियतं त्वदीयैरापूरयिष्यन्नवतं सचन्द्रं बिभर्ति रङ्गेश्वरपादरक्षे देवो महान् दर्शितसन्नतिस्त्वाम् परिष्कृतां मौक्तिकरश्मिजालैः पदस्य गोप्त्री भवती मुरारेः भवत्यनेकोर्मिसमाकुलानां पुंसां तमःसागरपोदपात्री इन्द्रवज्रा रङ्गेशपादप्रतिपन्नभोगां रत्नानुविद्धैर्महितां शिरोभिः मुक्तावदादां मणिपादुके त्वां मूर्तिं भुजङ्गाधिपतेः प्रदीमः उपजाति मुकुन्दपादावनिमौक्तिकैस्ते ज्योत्स्नामयं विश्वमिदं दिवापि वैमानिकानां न भजन्ति ये न व्यागोचदा मञ्जलिपद्मकोशाः समाश्रितानामनकां विशुद्धिं त्रासव्यपायं च वितन्वदी त्वं सायुज्यमापादयसि स्वकीयैर्मुक्ताफलैर्माधवपादुके नः अवैमि पादावनिमौक्तिकानां कीर्णामुदघ्रैः किरणप्ररोहैः यात्रोत्सवार्थं विहितां मुरारेरभङ्गुरामङ्गुरपालिकां त्वां शिवत्वहेतुं सकलस्य जन्तो स्रोतो विशेषैः सुभगामसङ्ख्यैः
मुक्ता मयूखैसुरसिन्धुमन्यां पुष्णासि रङ्गेश्वरपादुके त्वं रङ्गेशयानस्य पदावनित्वां लावण्यसिन्धोः सविधे निषण्णां परिस्फुरन्मौक्तिकजालदृश्यां प्रसूदिभिन्नां प्रदीयन्ति शुक्रिम् अवैमिरङ्गेश्वरपादरक्षे मुक्ता फलानि त्वयि निस्तुलानि तेनैव कल्पान्तरतारकाणां मुक्तानि बीजानि जगद्विधात्रा। वसन्ततिलकम् विक्रम्यमाणमभवत्क्षणमन्तरिक्षं मायाविना भगवदा मणिपादरक्षे व्योमापगा विपुलबुद्बुददर्शनीयैर्मुक्ता फलैस्तव शुभैः पुनरुक्ततारम् लक्ष्मीविहाररसिकेन पदावनित्वं रक्षाविधौ भगवदा जगदो नियुक्ता यत्त्वं तदर्हमिव दर्शयसि प्रभूतं मुक्ता मयूखनिकरेण विसृत्वरेण पादार्पणेन भवतीं प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि सम्भृतमौक्तिकश्रीः अङ्गीकरोषि चरणावनि कान्तिमग्र्यामुद्भिद्यमानकुमुदेव कुमुद्वदी त्वम् त्रय्यन्तकर्म्यतलवर्णसुधायितेन ज्योत्स्ना विकल्पितरुचा मणिपादुके त्वं मुक्ता मयि मुरभिदङ्घ्रिसरोजभाजां वर्णेन ते शमयसीव सदामवर्णम् वैकुण्ठपादनखवासन एव नित्यं पादावनि प्रसुवदे तव मौक्तिकानि अच्छिन्नतापशमनाय समाश्रितानामालोकमण्डलमिषादमृतप्रवासम् रामानुवृत्तिजडिले भरतस्य मौलौ रङ्काधिराजपदपङ्कजरक्षिणि त्वम् एकादपत्रितजगत्हृदयाद्वितीयं मुक्तां शुभिकृतवती नवमादपत्रं पादावनिस्फुटमयूखमधुप्रवाहा मुग्धा परिस्फुरति मौक्तिकपद्धतिस्ते रूढस्य रङ्गपतिपादसरोजमध्ये रेखात्मनः सुरतरोरिव पुष्पपङ्क्तिः आम्रेडितैः पदनखेन्दुरुचा मनोज्ञैर्मुक्तां शुभिर्मुरभिदो मणिपादुके त्वं स्वाभाविकीं सकलजन्तुषु सार्वभौमीं प्रायः प्रसक्तिममलां प्रकटीकरोषि निस्सीमपङ्कमलिनं हृदयं मदीयं नाथस्य रङ्गवसतेरधिरोढुमिच्छोः मातस्तवैव सहसा मणिपादरक्षे मुक्तां शवस्फटिकसौधतुलां नयन्ति श्यामा तनुर्भगवतः प्रतिपन्नतारा त्वं चन्द्रिका विमलमौक्तिकदर्शनीया स्थाने तदेतदुभयं मणिपादरक्षे बोद्धं क्षणान्नयति बुद्धिकुमुद्वतीं नः उद्गाढपङ्कशमनैर्मणिपादरक्षे मुक्तां शुभिर्मुरभिदो नखरश्मिभिन्नैः चूडापदेषु निहितात्रिदशेश्वराणां तीर्थोदकैः स्नपयसीव पदार्थिनस्तान् रङ्गेशपादनखचन्द्रसुधानुलेपं सम्प्राप्य सिद्धगुलिका इव तावकीनाः संसारसञ्ज्वरजुषां मणिपादरक्षे
सञ्जीवनाय जगतां प्रभवन्ति मुक्ताः भावोत्तरैरधिगदा भरतप्रधानैः प्रत्युक्तमौक्तिकमिषेण विकीर्णपुष्पा रङ्गेश्वरस्य नियतं त्वयि लास्यभाजो रङ्गस्थलीव ललिता मणिपादुके त्वं मन्ये मुकुन्दचरणावनिमौलिदेशे विन्यस्य देवि भवतीं विनतस्य शम्भोः आपादयन्त्यधिकृताः प्रतिपन्नतारं चूडातुषारकिरणं तव मौक्तिकौखैः पद्मापदेर्विहरदः प्रियमाचरन्ती मुक्ता मयूखनिवहैः पुरदो विकीर्णैः कन्दानि काञ्चनपदावनि पद्मिनीनां मन्ये विनिक्षिपसि मन्दिरदीर्घिकासु आशास्य नूनमनकां मणिपादरक्षे चन्द्रस्य वारिधिसुधा सहजस्य वृद्धिं धात्रीं मुकुन्दपदयोरनपायिनीं त्वां चोत्स्ना समाश्रयति मौक्तिकपङ्क्तिलक्ष्यात् ये नामके बिभवतीं विनयावनम्रैरुत्तं सयन्ति कृतिनः क्षणमुत्तमाङ्गैः ऋच्छन्ति रङ्गनृपतेर्मणिपादरक्षे त्वन्मौक्तिकौकनियतामिह ते विशुद्धिम् मालिनी अनुदिनललितानामङ्गुलीपल्लवानां जनितमुकुलशोभैर्देवि मुक्ता फलैस्त्वं प्रकटयसि जनानां पादुके रङ्गभर्तुः पदसरसिजरेखा पाञ्चजन्यप्रसूतिम् बलिविमथनवेलाव्यापिनस्तस्य विष्णोः पदसरसिजमाध्वी पावनी देवि नूनं जननसमयलग्नां जाह्ववी तावकानां वहति चरणरक्षे वासनां मौक्तिकानां मधुरिपुपदमित्रैर्वैरमिन्दोः सरोजैः शमयितुमिव ताराः सेवमानाश्चिरं त्वां प्रचुरकिरणपूराः पादुके संश्रितानां कलिकलुषमशेषं क्षालयन्तीव मुक्ताः मुकुलितपरितापां प्राणिनां मौक्तिकैस्वैरमृतमिव दुःखानामाद्रिये पादुके त्वां विषधर फणपङ्क्तिर्यत्प्रभावेन मन्ये ललितनडनयोग्यं रङ्गमासीन्मुरारेः सकृदविविनतानां त्रासमुन्मूलयन्तीं त्रिभुवनमहनीयां त्वामुपाश्रित्य नूनं न जहति निजकान्तिं पादुके रङ्गभर्तुश्चरणनखमणीनां सन्निधौ मौक्तिकानि भुवनमिदमशेषं बिभ्रदो रङ्गभर्तुः पदकमलमिदं ते पादुके धारयन्त्याः चिरविहरणखेदात् सम्भृतानां भजन्ति श्रमजलकणिकानां सम्पदं मौक्तिकानि प्रकटितयशसां ते पादुके रङ्गभर्तुर्द्विगुणितनखचन्द्रज्योतिषां मौक्तिकानां करणविलयवेला कादरस्यास्य जन्तोः शमयति परितापं शाश्वती चन्द्रिकेयं मन्दाक्रान्ता दिव्यं धाम स्थिरमभियतां देवि मुक्तामणीनां मध्ये कश्चित्
भवति मधुचित्पादुके तावकानां न्यस्तो नित्यं निजगुणगणव्यक्रिहेदोर्भवत्यामात्मज्योतिःशमिततमसां योगिनामन्तरात्मा शुद्धे नित्यं स्थिरपरिणतां देवि विष्णोः पदे त्वामास्थानीं ताममिदविभवां पादुके तर्कयामि आलोकैस्वैर्भुवनमखिलं दीपवद्व्याप्यकामं मुक्ताशुद्धिं यदुपसदनाद् बिभ्रदित्रासहीनाः प्राप्ता शौरेश्चरणकमलं पादुके भक्तिभाजां प्रत्यादेष्टुं किमपि वृजिनं प्रापिता मौलिभागं देवेन त्वं दशशतदृशा दन्दिराजस्य धत्से मूर्ध्न्यस्ता मुखपडरुचिं मौक्तिकानां प्रभाभिः नर्कुटकम् तव हरिपादुके पृथुलमौक्तिकरत्नभुवः प्रचलदमर्त्यसिन्धुलहरी सह धर्मचराः पदमचरामरं विदधते कथमम्बसदां प्रणदसुरेन्द्रमौलिफलितङ्करणाः किरणाः शिखरिणि कपर्दे कस्याभिक्षितिधरपदत्रायिणि तथा मुहुर्गङ्गामन्यां क्षरदि तव मुक्तामणिमहः मुदारम्भकुम्भस्थलमनुकलं सिञ्चति यथा निरालम्बो लम्बोदरकलभशुण्डारचुलकः पृथ्वी मुकुन्दपदरक्षिणि प्रगुणदीप्तयस्तावकाः क्षरन्त्यमृतनिर्झरं कमपि मौक्तिकग्रन्थयः मनागभिमनीषिणो यदनुषङ्गिनस्तत्क्षणाज्जरामरणदन्धुरं जगदि हन्ततापत्रयं शार्दूलविक्रीडितम् देवश्रीपदलाक्षया तिलकितस्तिष्ठत्युपर्येवते गौरीपादसरोजयावकधनी मूले समालक्ष्यते इद्धं जल्पदि दुर्मदान् मुरभिदशुद्धान्तचेडीजने प्रायस्त्वं मणिपादुके प्रहसिता मुक्ता मयूखश्चलाद गीति रङ्गेशचरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिश्वेदद्वीपमिव सह्यजाद्वीपम् इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे मुक्ता पद्धतिरष्टादशी। ॐ